स्वधास्तोत्रम् नारद उवाच स्वधापूजाविधानं च ध्यानं स्तोत्रं महामुने श्रोतुमिच्छामि यत्नेन वद वर। नारायण उवाच ध्यानं च स्तवनं ब्रह्मन् वेदोक्तं सर्वमङ्गलं सर्वं जानासि च कथं ज्ञातुमिच्छसि वृद्धये। शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरेत्। स्वधाम्नाभर्च्यो विप्रः श्राद्धं कुर्यात् अहं मतिः न भवेत् फलपाक् सत्यं श्राद्धस्य तर्पणस्य च। ब्रह्मणो मानसीं कन्यां शश्वतसुस्थिरयौवनां पूज्या वै पितृदेवानां श्राद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः। स्तोत्रं शृणु मुनिश्रेष्ठ ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणा यत्कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः स लभेत् श्राद्धसम्भूतं फलमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत साध्वीं पुत्रगुणान्वितं। स्त्रीणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। नित्या त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावतिरुभाव सृष्टो च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशस्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तत्सौचो सहसा सद्य स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमवाप्नुयात्। नारद उवाच स्वधा पूजाविधानं च ध्यानं स्तोत्रं महामुने श्रोतुमिच्छामि यत्नेन वद वर। नारायण उवाच ध्यानं च स्तवनं ब्रह्मन् वेदोक्तं सर्वमङ्गलं सर्वं जानासि च कथं ज्ञातुमिच्छसि वृद्धये। शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरेत्। स्वधाम्नाभर्च्यो विप्रः श्राद्धं कुर्यात् अहं मतिः न भवेत् फलपाक् सत्यं श्राद्धस्य तर्पणस्य च। ब्रह्मणो मानसीं कन्यां शश्वतसुस्थिरयौवनां पूज्या वै पितृदेवानां श्राद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै
स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः स्तोत्रं शृणुमुनिश्रेष्ठ ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणा यत्कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः स लभेत् श्राद्धसम्भूतं फलमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत साध्वीं पुत्रगुणान्वितं। त्रीणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। नित्या त्वं सत्यरूपासि पुण्यरूपासि सुब्रते आविर्भावतिरुभाव सृष्टो च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशस्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तत्सौचो सहसा सद्य स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमवाप्नुयात्। नारद उवाच स्वधा पूजाविधानं च ध्यानं स्तोत्रं महामुने श्रोतुमिच्छामि यत्नेन वद वर। नारायण उवाच ध्यानं च स्तवनं ब्रह्मन् वेदोक्तं सर्वमङ्गलं सर्वं जानासि च कथं ज्ञातुमिच्छसि वृद्धये। शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरेत्। स्वधाम्नाभर्चयो विप्रः श्राद्धं कुर्यात् अहं मतिः न भवेत् फलपाक् सत्यं श्राद्धस्य तर्पणस्य च। ब्रह्मणो मानसीं कन्यां शश्वतसुस्थिरयौवनां पूज्या वै पितृदेवानां श्राद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः स्तोत्रं शृणुमुनिश्रेष्ठ ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणा यत्कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः स लभेत् श्राद्धसम्भूतं फलमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत साध्वीं पुत्रगुणान्वितं। त्रीणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। नित्या त्वं सत्यरूपासि पुण्यरूपासि सुब्रते
आविर्भावतिरुभाव सृष्टो च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशस्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके श्वसंसदि तत्सौचो सहसा सद्य स्वदाशाविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमवाप्नुयात्। नारद उवाच स्वधा पूजाविधानं च ध्यानं स्तोत्रं महामुने श्रोतुमिच्छामि यत्नेन वद्वेदविदां वर। नारायण उवाच ध्यानं च स्तवनं ब्रह्मन् वेदोक्तं सर्वमङ्गलं सर्वं जानासि च कथं ज्ञातुमिच्छसि वृद्धये। शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरेत्। स्वधाम्नाभर्चयो विप्रः श्राद्धं कुर्यात् अहं मतिः न भवेत् फलपाक् सत्यं श्राद्धस्य तर्पणस्य च। ब्रह्मणो मानसीं कन्यां शश्वतसुस्थिरयौवनां पूज्या वै पितृदेवानां श्राद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः। स्तोत्रं शृणु मुनिश्रेष्ठ ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणा यत्कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः स लभेत् श्राद्धसम्भूतं फलमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत साध्वीं पुत्रगुणान्वितं। स्त्रीणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। नित्या त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावतिरुभाव सृष्टो च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशस्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके श्वसंसदि तत्सौचो सहसा सद्य स्वदाशाविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमवाप्नुयात्। नारद उवाच स्वधा पूजाविधानं च ध्यानं स्तोत्रं महामुने श्रोतुमिच्छामि यत्नेन वद्वेदविदां वर। नारायण उवाच ध्यानं च स्तवनं ब्रह्मन् वेदोक्तं सर्वमङ्गलं सर्वं जानासि च कथं ज्ञातुमिच्छसि वृद्धये।
शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरेत्। स्वधाम्नाभर्च्यो विप्रः श्राद्धं कुर्यात् अहं मतिः न भवेत् फलपाक् सत्यं श्राद्धस्य तर्पणस्य च। ब्रह्मणो मानसीं कन्यां शश्वतसुस्थिरयौवनां पूज्या वै पितृदेवानां श्राद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः। स्तोत्रं शृणु मुनिश्रेष्ठ ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणा यत्कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः स लभेत् श्राद्धसम्भूतं फलमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत साध्वीं पुत्रगुणान्वितं। स्त्रीणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। नित्या त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावतिरुभाव सृष्टो च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशस्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तत्सौचो सहसा सद्य स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमवाप्नुयात्। नारद उवाच स्वधा पूजा विधानं च ध्यानं स्तोत्रं महामुने श्रोतुमिच्छामि यत्नेन वद वेदविदां वर। नारायण उवाच ध्यानं च स्तवनं ब्रह्मन् वेदोक्तं सर्वमङ्गलं सर्वं जानासि च कथं ज्ञातुमिच्छसि वृद्धये। शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरेत्। स्वधाम्नाभर्च्यो विप्रः श्राद्धं कुर्यात् अहं मतिः न भवेत् फलपाक् सत्यं श्राद्धस्य तर्पणस्य च। ब्रह्मणो मानसीं कन्यां शश्वतसुस्थिरयौवनां पूज्या वै पितृदेवानां श्राद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः। स्तोत्रं शृणु मुनिश्रेष्ठ ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणा यत्कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो
वाजपेयफलं लभेत्। स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः स लभेत् श्राद्धसम्भूतं फलमेव न संशयः। स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत साध्वीं पुत्रगुणान्वितं। स्त्रीणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। नित्या त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावतिरुभाव सृष्टो च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशस्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तत्सौचो सहसा सद्य स्वधासाविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमवाप्नुयात्। नारद उवाच स्वधा पूजाविधानं च ध्यानं स्तोत्रं महामुने श्रोतुमिच्छामि यत्नेन वद वेदविदां वर। नारायण उवाच ध्यानं च स्तवनं ब्रह्मन् वेदोक्तं सर्वमङ्गलं सर्वं जानासि च कथं ज्ञातुमिच्छसि वृद्धये। शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरेत्। स्वधाम्नाभर्चयो विप्रः श्राद्धं कुर्यात् अहं मतिः न भवेत् फलपाक् सत्यं श्राद्धस्य तर्पणस्य च। ब्रह्मणो मानसीं कन्यां शश्वतसुस्थिरयौवनां पूज्या वै पितृदेवानां श्राद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः। स्तोत्रं शृणु मुनिश्रेष्ठ ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणा यत्कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः स लभेत् श्राद्धसम्भूतं फलमेव न संशयः। स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत साध्वीं पुत्रगुणान्वितं। स्त्रीणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। नित्या त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावतिरुभाव सृष्टो च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशस्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके स्वसंसदि तत्सौचो सहसा सद्य स्वधासाविर्बभूवः।
तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमवाप्नुयात्। नारद उवाच स्वधा पूजा विधानं च ध्यानं स्तोत्रं महामुने श्रोतुमिच्छामि यत्नेन वद वेदविदां वर। नारायण उवाच ध्यानं च स्तवनं ब्रह्मन् वेदोक्तं सर्वमङ्गलं सर्वं जानासि च कथं ज्ञातुमिच्छसि वृद्धये। शरत्कृष्णत्रयोदश्यां मघायां श्राद्धवासरे स्वधां सम्पूज्य यत्नेन ततः श्राद्धं समाचरेत्। स्वधाम्नाभर्चयो विप्रः श्राद्धं कुर्यात् अहं मतिः न भवेत् फलपाक् सत्यं श्राद्धस्य तर्पणस्य च। ब्रह्मणो मानसीं कन्यां शश्वतसुस्थिरयौवनां पूज्या वै पितृदेवानां श्राद्धानां फलदां भजे। इति ध्यात्वा शिलायां वा यथवा मङ्गले घटे दद्यात् पाद्यादिकं तस्मै मूले नेति श्रुतौ श्रुतम्। ॐ ह्रीं श्रीं क्लीं स्वधादेव्यै स्वाहेति च महामुने समुच्चार्य च सम्पूज्य स्तुत्वा तां प्रणमेद्विजः। स्तोत्रं शृणु मुनिश्रेष्ठ ब्रह्मपुत्रविशारद सर्ववाञ्छाप्रदं नृणां ब्रह्मणा यत्कृतं पुरा। श्रीनारायण उवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदेवारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति बलेश्च तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः स लभेत् श्राद्धसम्भूतं फलमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत साध्वीं पुत्रगुणान्वितं। स्त्रीणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। नित्या त्वं सत्यरूपासि पुण्यरूपासि सुव्रते आविर्भावतिरुभाव सृष्टो च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताः चतुर्वेदैः प्रशस्ताः कर्मिणां पुनः कर्मपूर्त्यर्थमेवेता ईश्वरेण विनिर्मिताः। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके श्वसंसदि तत्सौचो सहसा सद्य स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वाञ्छितं फलमवाप्नुयात्।